జయగురుదత్త శ్రీగురు ఓం శ్రీ గణేశాయ నమ శ్రీ సరస్వత్యే నమ శ్రీ పాదవల్లభ నరసింహ సరస్వతి శ్రీ గురుదత్తాత్రేయాయ నమ ఓం శ్రీకృష్ణాయ నమ శ్రీ గురుదత్త శ్రీ గురుదత్త అందరూ ఎలా ఉన్నారండి నేను బాగున్నాను ఈరోజు ఏడో శ్లోకం నేర్చుకున్నాము ఏడో శ్లోకం కూడా నాలుగు పాదాలు ఉంటాయి ఒక్కొక్క పాదాన్ని మూడు మూడు సార్లు చెప్పుకుందాం अस्माकं अस्माकं अस्माक विशिष्टाए अस्माकं विशिष्टाए अस्माक अस्माकं अस्माक विशिष्टाएं बोध बोधद्विजोत्तमा ताजोत्तम बोधद्विजोत्तमा जोत्तम नायका मम सैन्य नायका मम सैन्य नायका मम सैन्य साज्ञाथ्रवीमते सज्ञाथावी तान्द्रीम अस् अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तमा अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तमा अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तमा नायका मम सैन्यस्य साम्यार्थं तान् ब्रवीमिते नायका मम सैन्यस्य साम्यार्थं तान् ब्रवीमिते नायका मम मसैन्यस्य संज्ञार्थम तान् प्रवीमिते अस्माकं तु विशिष्टाय तानि बोधद्विचोत्तमा नायकं सान्यार्थं तान् ब्रवीमिते अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तम नायका मम सैन्यस्य सान्यार्थं तान् ब्रवीमिते अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तम नायका मम सैन्यस्य सान्यार्थं तान् ब्रवीमिते ఇప్పుడు ఎనిమిదో శ్లోకం చెప్పుకుందాం ఎనిమిదవ శ్లోకంలో కూడా నాలుగు పాదాలు ఉంటాయి ఒక్కొక్క పాదాన్ని మూడు మూడు సార్లు చెప్పుకుందాం భవాన్ భవాన్ భీష్మశ్చ కర్ణశ్చ भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च अश्वत्थामाविकर्णश्च अश्वत्थामाविकर्णश्च सौमद <Sert> <us> सौमदतिस्तथैव च सौमदतिस्तथैव च भवान् भीष्मश्च कर्णश्च क्रोपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च क्रोपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च क्रोपश्च समितिञ्जय

भवान् भीष्मश्च कर्णश्च क्रोपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदतिस्तथैव च भवान् भीष्मश्च कर्णश्च क्रोपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदतिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदतिस्तथैव च జ్ఞానానందమయం దేవం నిర్మల స్ఫటికా ఆధారం సర్వ విజ్ఞానం హయగ్రీవముపాస్మహే జై గురుదత్త శ్రీగురుదత్త అందరూ నేర్చుకోండి నా ఛానల్కి సపోర్ట్ చేయండి షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి మళ్ళీ కలుసుకుందామండి శ్రీ శ్రీగురుదత్త